मंत्रपुष्पं विजयाभय आयुरारोग्य नैकाभ्यसं राजद्वारे राजमुखे सर्वदा लिखितं तमा प्राकाममोक्ष चतुर्विधपुरुषार्थपरिचितं भवन्तो महन्दो नन्दो हरिवं रामोऽयं धाधान्याभूतस्तु विश्वयं सर्वपदनिरामतिजस्तु चतुस्सावेन्द्रं गोब्राह्मणेभ्यः शुभं लोकाः समस्ताः सुखिनो सर्वेषां सुखिनो भवन्तु हरिः ओम् राजा राष्ट्रग्रामे जमानाचार्य हस्तकपास्य वज्रग्रामे ब्राह्मणादीनां प्रवेशाय जातवर्णाय च व्याधेषु अभेषु वितनावसर्वदे सर्वपदसान्तु सर्वे जनाः सुखिनो भवन्तु चतुस्सावेन्द्रं गोब्राह्मणेभ्यः शुभं लोकाः समस्ताः सुखिनो सर्वे जनाः सुखिनो भवन्तु अष्टाक्षरेण द्वादशाक्षरेण पञ्चाक्षरेण हरिः ओम् ॐ नमो नारायणाय ॐ नमो भगवते वासुदेवाय ॐ नमः शिवाय ॐ गं गणपतये नमः ॐ शं शरवणाय नमः ॐ ऐं क्लीं सौं ॐ जुं विजयकनकदुर्गादेवतायै नमो नमः ॐ क्लीं कृष्णाय नमः